इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः दिव्यानन्द झा प्रथमम् मुख्य वार्ताः प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः दृश्य श्रव्य संवाद तन्त्रेण दूरसंचार नियामक प्राधिकरणस्य रजत जयन्ती समारोहं सम्बोधयिष्यति। नवदिल्ल्यां ह्यः भारतीय जनता पार्टीति दलस्य मुख्यालये दलाध्यक्षः जगत प्रकाश नड्डा चतुर्दश देशानां राजदूतैः समं समभाषत। असमे जलाप्लावेन विंशतिष् जनपदेष् प्रायः द्विलक्षं जनाः दुष्प्रभाविताः सन्ति। बैंकॉके चतुस्त्रिंशत्तम्यां थाईलैंड ओपन बैडमिंटन नायक स्पर्धा श्रृंखलायां भारतीयाः क्रीडकाः अद्य प्रभृति स्व प्रतिभा प्रदर्शनाय उद्यताः सन्ति। अपि च आईपीएल क्रिकेट स्पर्धा मालिकायां गतरात्रो नव मुम्बय्यां डेल्ही कैपिटल्स दलेन पंजाब किंग्स दलं पराजितम्। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः एकता भावनया युध्यते। संकटमिदं इदानीम् अपि पूर्णतः न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां च नैव आचरन्तु। अपि च अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने दृश्य श्रव्यान्तर्जालीय माध्यमेन दूरसंचार नियामक प्राधिकरणस्य रजत जयन्ती समारोहं सम्बोधयिष्यति। प्रधानमन्त्री मोदी अवसरेऽस्मिन् एकं प्रेषपत्रम् अपि प्रकाशयिष्यति। कार्यक्रमावधौ श्रीमोदी मद्रासस्थस्य भारतीय प्राविधिक संस्थानस्य नेतृत्वे अष्ट संस्थानानां बहुसंस्थागत सामूहिक परियोजना द्वारा विकसितं 5G टेस्ट बेड इत्येतस्य अपि शुभारम्भं करिष्यति। नवदिल्ल्यां ह्यः भारतीय जनता पार्टीति दलस्य मुख्यालये दलाध्यक्षः जगत प्रकाश नड्डा चतुर्दश देशानां राजदूतैः समं समभाषत। तेन भाजपा दलस्य कार्यक्रम योजना विषये अपि राजदूताः प्रबोधिताः। अत्र चर्चायाम् अमेरिका, ऑस्ट्रेलिया, कनाडा, इजराइल, डेनमार्क, भूटान, फिजी, केन्या, इंडोनेशिया, न्यूजीलैंड, फिलीपींस, श्रीलंका, सुरीनाम, डोमिनिक गणराज्यस्य च राजदूताः उपस्थिताः आसन्। असमे जलाप्लावेन विंशतिष् जनपदेष् प्रायः 2 लक्षं जनाः दुष्प्रभाविताः सन्ति। जलाप्लाव कारणात् मार्गाः, शस्यानि, आधारभूत संरचनाश्च दुष्प्रभाविताः दृश्यन्ते। अपरतः ऋतु विज्ञान विभागः अवोचत् यत् राजस्थान, पंजाब, हरियाणा, दिल्ली चेति उत्तर भारतीय राज्येष् आतप प्रकोपः किञ्चित् शैथिल्यम् अवाप्स्यति। देशे राष्ट्रव्यापि कोविड सूच्यौषध प्रदानाभियानान्तर्गतं साम्प्रतं यावत् 46,90,100,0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 00,
परिवार कल्याण मन्त्रालयेन उक्तं यत् ह्यः 9 लक्षाधिकानि सूच्यौषधानि जनेभ्यः दत्तानि। स्वस्थता प्रतिशतता साम्प्रतं 98.74 विद्यते। क्रीडावार्तासु बैंकॉके चतुस्त्रिंशत्तम्यां थाईलैंड ओपन बैडमिंटन नायक स्पर्धा श्रृंखलायां भारतीय क्रीडकाः स्व प्रतिभा प्रदर्शनाय उद्यताः सन्ति। स्पर्धा श्रृंखलेयम् अद्य प्रभृति आरभते। आईपीएल क्रिकेट स्पर्धा मालिकायां गतरात्रौ नव मुम्बय्यां डेल्ही कैपिटल्स दलेन पंजाब किंग्स दलं 17 धावनांकैः पराजितम्। अद्यतने द्वन्द्वे मुम्बय्याः वानखेड़े क्रीडांगणे सायं 7:30 मुम्बई इंडियंस दलं सनराइजर्स हैदराबाद दलेन समं स्पर्धिष्यते।